वात प्राणेन शिरोमयो भोः द्यावा पृथिवी पयसा पयोभिर्दावरे यज्ञये मा पुणेतां बृहद्भ्यः सवितास्त्रिभिः वर्षिष्ठैर्देवमन्मभिः अग्नदक्षैः पुनाहिमायेन देवा अपुणतायेनापो दिव्यङ्कषा तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुणेमहे यः पावमाने रध्यते ऋषभे सम्भृतं रसं सर्वं सपोतमश्नाते स्वदितं मातरिश्वना पवमानेर्यो अध्येते ऋषभे सम्भृतं रसं तस्मै सरस्वते दुहे क्षीरकं सर्पैर्मदोदकं पवमाने स्वस्तयने सुदीर्घाहि पयस्वते ऋषभे सम्भृतो रसः ब्राह्मणे समृतं इदं पवमाने दिशन्तु नः इमं लोकमधो अमं कामान् समर्धयन्तु नः देवैर्देवै समाभृताः पवमाने स्वस्तयने सुदीर्घाहि कृतश्च्युता ऋषभे सम्भृतो रसः ब्राह्मणे समृतकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पवमान्यपुनन्तु मा राजापत्यं पवित्रं सदोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं बोधं ब्रह्म पुणीमहे इन्द्रसुनेते सह मा पुनातो सोमस्वस्त्यावरुणः समीच्या नमो राजा प्रभृणाभिपुणात्मा जातवेदा मोर्जयन्त्या पुनातो भोर्भुवः सुवः तच्छंयोरावृणेमहे गातुं यज्ञाय गातुं यज्ञपतये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च जातुभेषजं षण्णो अस्त्वद्विपदे षञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। नो रुक्मौर्व्याव्यद्यो दुर्मर्षमायुश्रियरोचानः अग्निरमृतो अभवत्पयोः भर्यदेनं व्यवरजानयत्सुरेता भक्तोषा सा समानसा विरोते भावयते शिशुमगज्ञसमेते यावाक्षमारुक्मान्तर्विभाति देवा अग्नं धारयन्द्रविनोदाः विश्वारूपाणि प्रतिमुञ्चते कविप्रासाः वेद्भद्रं द्विपदे चतुष्पदे पिनाकमख्यत्सविता वरेण्यो न प्रयाणमुखसो विराजते पर्णोऽसि गरुत्माज्ञस्नुवत्य शिराः गायत्रं बृहद्रथन्तरे पक्षौ सोमा आत्मा छन्दाग्नस्यङ्गानि यजोऽग्नशिनामा वामदतनोर्वामदेव्यं यज्ञायज्ञयं पुच्छ सभाः सुपर्णोऽसि गरुत्मान् दिवं गच्छ स्वः विष्णोः कर्माणि पश्यत यतो विष्णोः सपत्नः गायत्रं छन्द आरोह पृथिवे मनुविक्रामस्व विष्णोः क्रमस्यभिमातिहात्रेष्टो भञ्छन्द आरोह अन्तरिक्षमनुविक्रामस्व विष्णोः क्रमस्य राति यतो हन्ता जागतं छन्द आरोह दिवमनुविक्रामस्व विष्णोः क्रमस्य शत्रो यतो हन्तानुष्टुभच्छन्द आरोह दिशो न विक्रामस्व अक्रन्ददग्न्यच्चनयन्निभस्योक्षमारेरेहद् समञ्जन् ज्ञानो विहेमिद्वा अख्यदारोदसे भानुना वात्यन्तः अग्नेभ्यावर्तन्नभिमानवर्तस्वायोषा वर्चसा प्रजया धनेन। सन्यामेधया रय्या पोषेण अग्ने अङ्गिरसदन्ते सन्त्वामृतसहस्रं उपावृधाः अदापोषस्य पोषेण पुनर्नो नष्टमाकृधि पुनर्नो रयमाकृधि पुनरोर्जानिवर्तस्व पुनरग्न इषायोषा पुनर्नः पाह्यग्नः सह सहरय्या निवर्तस्वाग्ने पिण्डस्वधारया विश्वप्स्न्या विश्वतस्परे आत्वाहर्षमन्तरभूध्रुवस्तिष्ठावे चाचलेः विषत्वा सर्वा वाञ्छन्त्वमात्वद्राष्ट्रमधिभ्रसत् उदुत्तमं वारुणपाशमस्मदवादमं विमध्यमग्श्राद्धाय अथाः वयमादित्यं व्रते तवानागसो अदेतये स्यामाम् अग्रह बृहन् उषसा मूर्ध्वो अस्ता निर्जगन्वान् तमासो ज्योतिषागात् अग्नर्भानुनारुषता स्वङ्ग आजातो विश्वासद्मान्यप्राह हग्नाशशोचषद्वसोरन्तरिक्षसद्धोता वेदिषदते धर्दुरोणसत् रषद्वारसद्रतसद्यो मसदब्जागोजारतज अद्रजारतं बृहत् सेदत्वं मातुरस्या उपस्थे विश्वान्यग्न वयुनानि विद्वान् मैनान् तपसामार्चिषाभिशोच अन्तरस्याग्नशुक्रज्योतिर्विभाहे अन्तरग्नरुचा त्वमुखायाः सदने स्वे तस्यास्त्वग्नहरसातपञ्जातवेद शिवो भव शिवो भूत्वा मह्यमग्ने अथो सेद शिवस्त्वं शिवा कृत्वा दिशः सर्वा स्वं योनिमिहासदः दिवस्परे प्रथमं जज्ञे अग्निरस्मद्वितीयं परे जातवेदाः तृतीयमप्सु नृमणा अजस्रमिन्धान एणञ्जरते स्वाधेः विद्मा ते अग्नेत्रेधात्रयाणे विद्मा ते धाम विभृता पुरुत्रा विद्मा ते नाम परमं गुहायद्विद्मा तमुत्सं यथा आजगन्था समुद्रे त्वा नृमणा अप्सन्तर्नृचक्षा एध दिवो अग्नौ धन् तृतीये त्वा रजसि तस्थैवाग्नसमुपस्थे महिषा वर्धन् अक्रन्ददग्न्यस्तनयं निभद्योक्षमा हेरेहद्वेरुधः सद्यो जज्ञानो विहेमिध्वा अख्यदारोदसे भानुना भात्यन्तः श्रीणामो दारो दरुणोरयेणां मनीषाणां प्रार्पणस्वामा गोपाः पशुः सह स्व अप्स्वराजा विभात्यग्र उषसा मिधानः विश्वस्य केतुर्भुवनस्य गर्भ आरोदसे अपृणा जायमानः वेलुञ्चिदद्रेमभिणत्परायञ्जनाय दग्निमयदञ्च पञ्च मुषिक्पावको आरते स्वमेधा। मर्तेष्वग्निरमृतो निधाये ययार्ते धूममारुषं भरिभ्रदुच्छुक्रेण शोचिषाद्यामिनक्षन् दृशानो रुक्मउर्व्याव्यद्योद्वर्मर्षमायुश्रियरुचानः अग्निरमृतो अभवद्वयोभिर्यदेन यौरजनयत्सुरेताः यस्ते अद्य कृणवद्भद्रशोचे पूपन्देव घृतवन्तमग्ने प्रतन्नाय प्रतरं वस्यो अच्छाभिसुम्न देवभक्तं यविष्ठा आतं भजसो स्रवसेष्मग्न उग्ध उग्ध आभज शस्यमाने प्रियस्वर्ये प्रियो अग्नाभावात्युज्जातेन भिनददुज्जनित्वैः त्वामग्ने यजमाना अनद्योन् विश्वावसो दधिरे वार्याणे त्वया सह द्रवेणमिच्छमाना मृजङ्गमन्दमुसुजो विवव्रः अस्ताव्यग्निर्नराग्निशुषेवो वैश्वानर ऋषेभ्यः स्वामा गोपाः अद्वेषेद्या वा पृथिवेहो वेम देवा दत्तरयमस्मे सुवीरम्। समेधाग्नन्दो वस्यदघृतर्बोधयतातिथ्यम् आस्मिन् हव्याजोहोतना उदत्वा विश्वे देवा अग्ने भरन्तु चित्तेभिः स नो भव शिवस्त्वज्ञ सुप्रतेः गो विभावसुः प्रेदग्ने ज्योतिष्मान्याहि शिवेभिरर्चिभिष्ट्वां बृहद्भिर्भानुभिर्भासं माहिघ्नसे तन्वाः प्रजाः अक्रं ददग्नस्तनयन्निवद्योक्षामा पेरेहद्वेरुधः समञ्जन् सद्यो जज्ञानो विहेमिद्धो अक्षदारोदसे भानुना भात्यन्तः प्रप्रायमग्निर्भारतस्य षण्डव्यत्सौर्यो न रोचत बृहद्भाः अभयः पूर्वं प्रतानास्वतस्थौ देदाय देव्यो अतिथिः शिवो नः आपो देवे प्रतिगृभ्णेत भस्मै तत्स्योन कृणुध्वग्सुरभाओ लोके तस्मै नमन्ताञ्जनायत्स्वपत्न्यर्मातेव पुत्रं बिभृताप्स्वेनत अप्स्वज्ञसदिष्टवसौषाधिरणो रुध्यसे गर्भे सञ्जायसे पुनः गर्भो अस्योषधीनां गर्भो वनस्पतीनां गर्भो विश्वस्य भूतस्याग्ने गर्भो अपामासे प्रसद्य भस्माना योनिमपश्चा पृथिवीमग्ने सग्सृज्य मातृभिष्टं ज्योतिष्मान् पुनरासादः पुनरासद्य सदानमपश्चा पृथिवीमग्ने शेषे माधुर्यथोपस्थेऽन्तरस्याग्ने शिवतामः पुनरोर्जानिवर्तस्व पुनरग्न इषायोषा पुनर्नः पाक्यग्रहसः सहरय्यानिवर्तस्वाग्ने पिन्वस्वधारया। विश्वप्स्न्याः विश्वतस्परे बोधा मे अस्य वचसोऽयविष्ठमग्निष्ठस्य प्रभृतस्य स्वधावः याति त्वा अणत्वा गृणाति वन्दारुष्ट तन्वं वन्दे अग्ने सबोधिसूर्यर्मघवावसोपते वसुधावन् योऽध्यस्मद्वेषाग्रसि विश्वकर्मणे स्वाहा। पुनस्त्वादित्या रुद्रावसावसमिन्धतां पुनर्ब्रह्माणो वसुनेधयज्ञैः घृतेन त्वं तन्वं वर्धयस्व सत्याः सन्तु यजमानस्य कामा स्वाहा। अपेतवे तवे च सर्पतातो यत्र स्थपोराणाय जनोतनाः अदाद्यमो वसानं पृथिव्या अक्रन्निमं पितरो लोकमस्मै संज्ञानामसि कामधरणं मयेत् कामधरणं भूयात्। अग्निर्भस्मास्यग्निः पुरेशमसे चितस्थपरिचिता ऊर्ध्वचितश्रयध्वम् अयज्ञ सो अग्निर्यस्मिन् सोममिन्द्रसुतं दधे जठरे वावसानः सहस्रयं वाजमत्यन्न सप्त्यज्ञससवान् संस्तोयसे जातवेदः। अग्नयत्ते दिवि वक्षः पृथिव्यां यदोषधे स्वप्स्वाय जत्रां येनान्तरिक्षमुर्वाततन्धत्वेषः स भानुरर्णवो नृचक्षाः। अग्नेः दिवो अर्णमच्छाः जिघास्यच्छा देवां ओजषधिज्ञाये आरोचने परस्तात् सूर्यश्च याश्चावस्थाः द्वपतिष्ठन्त आपाः। पुरेष्यासो अग्नयः प्रावणेभिः सजोषसः जुषन्ताः यज्ञमद्रुहानमिव इषो महेः। इळामग्नपुरुदग्सग्सनिङ्घोष्वश्वत्तमग्न हवमानाय साधा स्यान्न सोनुस्तनय बीजावाग्नसाते स्वमतिर्भूत्वस्मै। अयं ते योनिरृत्वियो यतो जातो अरोचथाः तञ्जानन्नग्न आरोहाधानो वर्धयारयम्। अयमिह पच्यतासि तया देवतायाङ्गिरस्व ध्रुवासेदा परिचिदासि तया देवतायाङ्गिरस्व ध्रुवासेदा। लोकं प्रणच्छिद्रं प्रणाथो सेदध्रुवा त्वम् इन्द्राग्ने त्वा बृहस्पतिरश्मिन्योना अशेषदन् ता अस्य सोददोहसः सोमग्निश्रेणन्ति प्रश्नायः। जन्मं देवानां विससृष्वारो जने दिवः इन्द्रं विश्वाः अवेवृधन् समुद्रव्याजसंगिराः रथेतामग्रथेनां वाजानाग् सत्पतिं पतिं समेतज्ञसङ्कल्पधाज्ञसम्प्रेयौरोचिष्णु सोमनस्य माना। एष यूयमोर्जमभिसंवसानो संवामनाग्यसि संव्रता समोचित्तान्याकरम् अग्ने पुरेष्याधिपा भवत्वन्न इषमोर्जं यजमानाय धेः अग्ने त्वं पुरेष्योरयिमान् पुष्टिमां असि शिवा कृत्वादिशः सर्वास्मन् योनिमिहासदः भवतन्नः समानसौ सचेतसा अर्पसौ मा यज्ञज्ञासिष्टं मा यज्ञपातिं जातवेदसौ शिवो भवतमद्यनाः माते वा पुत्रं पृथिवे पुरेष्यमग्निज्ञ स्वेयोना अभारुखा तां विश्वैर्देवैर्ऋतुभिः संविधानः प्रजापतिर्विश्वकर्मा विमुञ्चतो असन्वन्दमय जमानमिच्छस्तेनस्तेत्यामन्वेहितस्कारस्य अन्यमस्मदिच्छसाता इत्या नमो देवे निररते तुभ्यामस्तु नमस्तु ते निररते दिग्मते जयस्मयं विश्रता बन्धमेतम् यमेन त्वं यम्यासं विधानोत्तमेनागे अधिरोहयैनम् यस्यास्ते घोर आसञ्जहाम्येषां बन्धानामवसर्जनाय यां त्वाजनो भूमिरिति प्रमन्दते निररजं त्वाहं परे वेद विश्वताः यं ते देवे निररतिराबबन्धपाशं ग्रीव स्वाविधृत्यं तं ते विश्याम्यायोषो न मध्यादधैतं पितुमध्यप्रसोतः नमो भूत्यय्यदञ्चकार निवेशनः सङ्गमानो वसोनां विश्वारोपभिचष्टे सचेभिः देव एव सविता सत्यधर्मेन्द्र अतस्थौ समरे पाथिनाम् सेरायुञ्जन्ते कवयो युगा वितन्वते पृथक् धीरा देवेषु संनया तुणक्तसेरावियुगातानुध्वं कृते यो नो वपतेह बीजम् गिराजश्रोष्यसभारा असन्नोनदेययत्सृण्य अक्वमेयात् सुनज्ञ सुफाला विकृषन्तु भूमिज्ञ सुनङ्केनाशा अभियन्तु वाहैः सुनाशेरा हविषा दोषमाना सुपिप्पला ओषधे कर्तमस्मे घृतेन सीता मधुना समज्जतां विश्वैर्देवैर्नमता मरुद्भिः ऊर्जस्वती पयसा पिन्वमानास्मान् सेते पयसाभ्याववृत्स्व लाङ्गलं पवेरवत्सुषवज्ञसोमपित्सारो तदुद्वापतिगामव्यं प्रफर्व्यञ्च पेवारे प्रस्थावद्रथवाहनम् कामङ्गमदुघधुक्ष्वमित्राय वरुणाय च इन्द्रायाश्वेभ्यां पूष्णे प्रजाभ्य ओषधेभ्यः विमुच्यध्वमग्न्या देवयाना अगन्मतमासस्पारमस्यां ज्योतिरापामा। सजोरब्धो अयावोभिः सजोरुषा अरुणेभिः सजोषसा अश्विना दग्धसोभिः सजोस्वोर एतशेन सजोर्वैश्वानर इळया घृतेन स्वाहा। या ओषधेः पूर्वा जाता देवेभ्यस्त्रयुगं पुरा मनैन बभ्रूणा महज्ञ धामानि सप्त च शतं वो अम्बधामानि सहस्रमुतवोरुहाः अधा शतक्रत्वो योऽयमिमं मे अगदं कृता ओषधे प्रतिगृह्णेत भस्मै तत्स्योन कृणुध्वज्ञस्वरभाओ लोके तस्मै नमन्ताञ्जनयत्स्वपत्न्यर्मातेव पुत्रं बिभृताप्स्वेन ते अप्स्वज्ञ सदिष्टवसौषधिरणोरुध्यसे गर्भे सञ्जायसे पुनः गर्भो अस्योषधीनां गर्भो वनस्पतीनां गर्भो विश्वस्य भूतस्याग्ने गर्भो अपामासे प्रसद्य भस्माना योनिमपश्चा पृथिवीमग्ने सज्ञसृज्य मातृभिष्टं ज्योतिष्मान् पुनरासदः पुनरासद्य सदनमपश्चा पृथिवीमग्ने शेषे माधुर्यथोपस्थेऽन्तरस्याग् शिवतमः पुनरोर्जा निवर्तस्व पुनरग्न इषायोषा पुनर्नः पाह्यग्नः सः। या ओषधेः पूर्वाः जाता देवेभ्यस्त्रियुगं पुरा मनैन बभ्रूणा महज्ञ धामानि सप्त च शतं वो अम्बधामानि सहस्रमुतवोरुहाः अधा शतक्रत्वो यूयमिमं मे अगधं कृता ओषधे प्रतिगृह्णेत पुष्पवते प्रसोवरीः अश्वा इव सजत्वारेर्वेरुधः पारयिष्णवाः ओषधेरिते मातरस्तद्वो देवेरुपब्रुवे सनयमश्वङ्गां वासा आत्मानन्तवा पुरुषा अश्वत्थे वो निषदनं पर्णे वो वसतिष्कृता वो भाजयित्किलासथ यत्सनवधपुरुषम् यत्रौषधे समग्मदराजानः समेता इव विप्रस उच्यते भृषग्रक्षोहामेव चातनः अश्वावते सोमावते मोऽव्ययन्ते मुदोजसम् आवित्स्य सर्वा ओषधिरश्मारिष्टदादये उच्छुष्मा ओषधीनां गावो गोष्ठ दिव्यरते धनज्ञसनिष्यन्ते नामात्मानन्तवा पुरुषा यष्क्रदर्नाम वो माधातो यो यज्ञस्थनिष्कृतेः सेराः पातत्रणे स्तनयदामयति निष्कृता अतिविश्वाः परेष्ठास्तेन एव व्रजमक्रमः ओषधे प्राचुच्यवुर्यत्किञ्च तन्वोरपाः यदि मा वाजयन्नहमोषधेर्हस्ता आदधे आत्मा यक्ष्मस्य नश्यति पुराजेव गृभो यथा। यस्यौषधे प्रसर्पथाङ्गमङ्गं परस्परः ततो यक्ष्मं विबाधध्व उग्रो मध्यमशिरे वा साकं यक्ष्म प्रपादचाशेन किकिदेविना साकं वातस्य ध्राज्या साकन्नस्य निहाकया अन्यावो अन्यामवत्वन्यान्यस्या उपावता ताः सर्वाः संविधाना इदं मे प्रावदावचाः या फलिनेर्या फला पुष्प याश्च पुष्पिणेः बृहस्पति प्रसोतास्तानो मुञ्चन्त्वज्ञः सः मुञ्चन्तो मासपथ्यादथो वरुण्यादुता अथो यमस्य पड्वेषात् सर्वस्मात् देवकिल्बिषात् अवयते समावदन्त दिव ओषधयस्परे यञ्जीवमश्नवामहेन सरेष्याद् ओरोषः या ओषधे सोमराज्ञे बह्वे सदवे चक्षणाः तासामसि त्वमत्तमारङ्कामाय सज्ञहृदे या ओषधे सोमराज्ञर्विष्ठेदा पृथिवी मनो बृहस्पति प्रसोता अस्यै संदत्त वीर्यम् याश्चेदमोपशृण्वन्ति याश्च दूरं परागताः सर्वाः सङ्गत्य वेरुदोऽस्यै संदत्त वीर्यम् नाशयित्रे बलासस्यार्षस उपचितामसि अथो सतस्य यक्ष्माणां पाकारोरसि नाशने मा वो रिषत्खनिता यस्मै चाहं खणामि वः विपच्च दुष्पदस्माकज्ञ सर्वमस्त्वनातुरम् ओषधयः संवदन्ते सोमेन सह राज्ञा यस्मै कृणोति ब्राह्मणस्तज्ञराजन् वारयामसे त्वां गन्धर्वा खड्गस्त्वामिन्द्रस्त्वां बृहस्पतेः त्वामोषधे सोमो राजा विद्वान् यक्ष्मादमुच्यत त्वमुत्तमास्योषधे तव वृक्षा उपस्तयः उपस्थिरस्तु सोऽस्माकं यो अस्माँ अभिदासति मामाहिज्ञासे। पृथिव्यायो वादिवज्ञ सत्यधर्मां व्यानट् यश्च अवश्चन्द्राः प्रथमो जजान कस्मै देवाय हविषा विधेम अभ्यावर्तस्व पृथिवी यज्ञेन पयसा सह पपान्ते अग्निर्षितो आरोहत् अग्ने यत्ते शुक्रं यच्चन्द्रं यत्पोतं यच्च यज्ञियम् तद्देवेभ्यो भरामसे एषमोर्जामहमित आदमृतस्य योनिं महिषस्य धाराम् आमाघोषो विषत्वा तनोषु जहामि सेदिमनिरममीवाम् अग्ने तव श्रवो वयो महिभ्राजन्ते अर्चयो विभावसो बृहद्भानो सवसा वाजमुग्ध्यं दधासि। दासुषे गवे पावकवर्चा शुक्रवर्चा अणोणवर्चा उदयर्षि भानुना पुत्रो मातरा विचरण्युपावसि प्रणक्षे रोदसी उभे। ओहो नपाज्जातवेदस्वस्तिभिर्मन्दस्वधीतिभिर्हितः एषः सन्दाध्वर्भोरे वर्पसश्छिद्रोतयो वामजोतः हिरज्जन्नग्ने प्रथयस्व जन्तुभिः रश्मेरायो अमर्त्या सदा हर्षतस्य वपोषो विराजस्य प्रणक्षे सानसंक्रतुम् निष्कर्तारामध्वरस्य प्रचेतसं क्षयन्तज्ञ राजसोमहः रातिं रामस्य सुभगां महेमिष दधासि सानसिग्रयम् ऋतावानं महिषं विश्वदर्शतमग्न्यग्सुम्नाय दधिर पुरोजनाः श्रुत्कार्णज्ञसप्रथस्तमं त्वा गिरा दैव्यं मानुषायुगा आप्यायस्व समेदुते विश्वतः सोमवृष्ण्यं भवावाजस्य सङ्गथे सन्ते पयाज्ञसि समोयन्तु वाजा संवृष्ण्यान्यभिमाति शाः आप्यायमानो अमृताय सोमदिवे स्रवाज्ञस्युत्तमाने धिष्वा आप्यायस्वमदिन्तम सोमविश्वेभिरज्ञसुभिः भवानः सप्रथस्तमः सखा वृधे आते वत्सोमनो यमत्परमाच्यत्सधस्थात् अग्ने त्वां कामया गिरा त्वभ्यन्ता अङ्गिरस्तमविश्वास्वक्षितया पृथक् अग्ने कामाय मिरे अग्निः प्रियेषु धामसु कामो भूतस्य भव्यस्य सम्राळे को विराजते। मये गृह्णाम्यग्रे अग्निराजस्पोषाय सुप्रजास्त्वाय सुवीर्याय मामो देवताः सचन्ताम् अपां पृष्ठमासि योनिरग्नः समुद्रमभितपिण्डमानम् वर्धमानो महा आच पुष्करे दिवो मात्रयावरिम्णा प्रधस्व ब्रह्मा जज्ञानं प्रथमं पुरस्ताद्विषे मतस्वरुचो येन आवह स बुध्न्या उपमा अस्य पृष्ठा सतश्च योनि मसातश्च विवाह हिरण्यगर्भः समावर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवेन्द्यामुते मां कस्मै देवाय हविषाः विधेमा। जप्सश्च स्कन्दपृथिवे मनुद्यामिमं च योनिमनुयश्च पूर्वाः समानं योनिमनो सञ्चरन्तं द्रप्सञ्जोहोम्यनो सप्तहोत्राः नमोऽस्तु सर्पेभ्यो ये के च पृथिवे मणा ये अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः। या इषावो यातु धानानां ये वा वनस्पतिर्गरणो ये वा वटेषु शरदे तेभ्यः सर्पेभ्यो नमः। ಆದ ಜಗನ್ಮಾತೆಯ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಇದೀಗ ಮಾಂಗಲ್ಯ ಪೂಜಾ ವಿಧಿಯನ್ನು ನಿರ್ವರ್ತಿಸುತ್ತಿರುವುದನ್ನು ತಾವು ಗಮನಿಸುತ್ತಿದ್ದೀರಿ. ಜಗಜ್ಜನನಿಯಾಗಿ, ಸಮಸ್ತ ಲೋಕದ ರಕ್ಷಕಿಯಾಗಿ, ಸಮಸ್ತ ಲೋಕಕ್ಕೆ ಬರುವ ಆಪತ್ತುಗಳನ್ನು ನಿವಾರಿಸುವಂತಹ ಮಹತ್ತರ ಶಕ್ತಿ ಸ್ವರೂಪಿಣಿಯಾಗಿ ವಿರಾಜಮಾನಳಾಗಿದ್ದಾಳೆ. ಜಗನ್ಮಾತೆ ಧಾರ್ಮಿಕರ ವಿಷಯದಲ್ಲಿ ಅತೀವ ಕೋಮಲಳಾಗಿ, ಅಧಾರ್ಮಿಕರ ವಿಷಯದಲ್ಲಿ ಅತೀವ ಕಠೋರವಾದಂತಹ ನಿರ್ಣಯವನ್ನು ಹೊಂದುವಂತಹ ಸ್ವಭಾವವನ್ನು ಹೊಂದಿದ್ದಾಳೆ. ಸೃಷ್ಟಿ, ಲಯ ಇವೆರಡೂ ಕೂಡ ಈ ಜಗತ್ತಿನ ಎರಡು ತುದಿಗಳು. ಆದ್ದರಿಂದಾಗಿ ಸೃಷ್ಟಿಗೆ ಲಯವು ಪ್ರಧಾನವಾದಂತಹ ಕಾರಣ. ಆದ್ದರಿಂದ ಈ ಜಗತ್ತಿನಲ್ಲಿರುವಂತಹ ಎಲ್ಲ ವಿಧವಾದಂತಹ ವಸ್ತುಗಳಿಗೂ ಕೂಡ ಸೃಷ್ಟಿ ಇದ್ದಾಗಲೆಲ್ಲ ಲಯ ಎನ್ನುವುದು ಅನಿವಾರ್ಯವಾಗಿ ಇರುತ್ತದೆ ಎನ್ನುವುದನ್ನು, ಸತ್ಯವನ್ನು ಜಗನ್ಮಾತೆ ಸರ್ವದಾ ತಿಳಿಸುತ್ತಿರುತ್ತಾಳೆ. ಅಧಾರ್ಮಿಕರಾಗಿ ಯಾರು ನಿಯಮಗಳನ್ನು ಅತಿಕ್ರಮಿಸಿ ವ್ಯವಹರಿಸುತ್ತಾರೆಯೋ ಅವರ ಲಯವು ಶೀಘ್ರವಾಗಿಯೇ ನಡೆಯುತ್ತದೆ. ಅವಳು ಸದಾ ಸರ್ವದಾ ಧರ್ಮವನ್ನು ಪರಿರಕ್ಷಿಸುತ್ತಾ ಈ ಜಗತ್ತಿನ ಒಳಿತಿಗಾಗಿ ತನ್ನೆಲ್ಲ ವಿಧವಾದಂತಹ ವೈಭವವನ್ನು ಧಾರೆ ಎರೆಯುತ್ತಿರುತ್ತಾಳೆ. ಆ ಜಗನ್ಮಾತೆ ತಾನೇ ಅನೇಕ ವಿಧವಾದಂತಹ ವಸ್ತುಗಳಾಗಿ ಪರಿಣಮಿತಳಾಗಿ ಎಲ್ಲರಿಗೂ ಬೇಕಾದ ಪೋಷಣೆಯನ್ನು ನಿರ್ವಹಿಸುತ್ತಾಳೆ. ತಾಯಿಯಂತೆ ಈ ಜಗತ್ತನ್ನು ಪೋಷಿಸುವಂತಹ ಜಗನ್ಮಾತೆಯ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ಮಾಂಗಲ್ಯ ಪೂಜಾ ವಿಧಿಯನ್ನು ತಾವಿದೀಗ ವೀಕ್ಷಿಸುತ್ತಿದ್ದೀರಿ. ಗಂಧ, ಅಕ್ಷತೆ ಮೊದಲಾದಂತಹ ಶುಭದ್ರವ್ಯಗಳಿಂದ ಈ ಮಾಂಗಲ್ಯ ಪೂಜಾ ವಿಧಿಯನ್ನು ನಿರ್ವರ್ತಿಸುತ್ತಿದ್ದಾರೆ. ಅಲಕ್ಷ್ಮೀರ್ಮೇ ನಶ್ಯತಾಂ ತ್ವಾಂ ಋಣೆ ಎನ್ನುವಂತಹ ಭಕ್ತರ ಪ್ರಾರ್ಥನೆಯಲ್ಲಿ ಅತ್ಯಂತ ಮುಖ್ಯವಾದದ್ದು. ಅಲಕ್ಷ್ಮಿ ಅಂದರೆ ಮಂಗಳಕ್ಕೆ ವಿರುದ್ಧವಾಗಿರುವಂತಹ ಅಮಂಗಳ ವಿಷಯಗಳು ಎಂದರ್ಥ. ನನ್ನಲ್ಲಿ ಅಡಕವಾಗಿರುವ ಅಥವಾ ಬೇರೆ ಬೇರೆ ಕಾರಣಗಳಿಂದ ಬಂದೊದಗಿರುವಂತಹ ಅಮಂಗಳ ವಿಷಯಗಳು, ಅಮಂಗಳ ಚಿಂತನೆಗಳು, ಅಮಂಗಳ ಕೃತಿಗಳು ನಶಿಸಲಿ. ಶುಭಕರವಾದಂತಹ, ಲಕ್ಷ್ಮೀಪ್ರದವಾದಂತಹ ಜಗನ್ಮಾತೆಯ ಸ್ಥಿರವಾದಂತಹ ಅನುಗ್ರಹ ಪ್ರಾಪ್ತವಾಗಲಿ ಎನ್ನುವಂತಹ ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡುತ್ತಾ ಈ ಸಂದರ್ಭದಲ್ಲಿ ಈ ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಮಾಂಗಲ್ಯ ಪೂಜಾ ವಿಧಿಯನ್ನು ನಿರ್ವರ್ತಿಸುತ್ತಿದ್ದಾರೆ. ಮಂಗಳ ದೇವತೆಯಾಗಿ ಜಗನ್ಮಾತೆ ಈ ಜಗತ್ತಿಗೆ ಪರಿಚಿತಳು. ಎಲ್ಲ ವಿಧವಾದಂತಹ ಶುಭ ಕಾರ್ಯಗಳಲ್ಲಿಯೂ ಕೂಡ ಆ ಜಗನ್ಮಾತೆಯನ್ನು ಆರಾಧಿಸಲಾಗುತ್ತದೆ. ಯಾವ ಜಗತ್ ಸೃಷ್ಟಿ ಸ್ಥಿತಿ ಲಯಗಳಿಗೆ ಕಾರಣೀಭೂತಳಾಗಿರುವ ಜಗನ್ಮಾತೆಯ ಅನುಗ್ರಹದಿಂದ ಅಶುಭಗಳೆಲ್ಲವೂ ದೂರವಾಗಿ ಶುಭವು ಪ್ರಾಪ್ತಿಸುತ್ತದೆಯೋ ಅಂತಹ ಜಗನ್ಮಾತೆಯ ದಿವ್ಯವಾದಂತಹ ಅನುಗ್ರಹವನ್ನು ನಾವು ಈ ಸಂದರ್ಭದಲ್ಲಿ ಪ್ರಾರ್ಥಿಸೋಣ. ಈ ಜಗನ್ಮಾತೆಯ ದಿವ್ಯವಾದಂತಹ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಎಲ್ಲ ಸದ್ಭಕ್ತರಿಗೂ ಶುಭವನ್ನು ಉಂಟು ಮಾಡುತ್ತದೆ ಎನ್ನುವುದರಲ್ಲಿ ಸಂದೇಹವಿಲ್ಲ. ಇದೀಗ ಮಾಂಗಲ್ಯ ಧಾರಣೆಯ ಸುಮುಹೂರ್ತ ಸನ್ನಿಹಿತವಾಗುತ್ತಿದೆ. ಪರಮಾತ್ಮನ ಕರಕಮಲಗಳಿಂದ ಆ ಜಗನ್ಮಾತೆಯ ಕೊರಳಲ್ಲಿ ವಿರಾಜಮಾನವಾಗುವ ಈ ಮಾಂಗಲ್ಯವನ್ನು ನಾವು ಈ ಸಂದರ್ಭದಲ್ಲಿ ವೀಕ್ಷಿಸೋಣ. ಪರಮಾತ್ಮನ ಕರಕಮಲಗಳು ನಿತ್ಯವೂ ಒಂದು ಕೈಯಿಂದ ಭಕ್ತರ ರಕ್ಷಣೆ, ಇನ್ನೊಂದು ಕೈಯಿಂದ ಭಕ್ತರ ರಕ್ಷಣೆಗೆ ವಿಘಾತವನ್ನು ಉಂಟು ಮಾಡುವಂತಹ ರಾಕ್ಷಸ ಸಂಹಾರ, ಇವೆರಡನ್ನೂ ಮಾಡುವಂತಹ ಪರಮ ಪವಿತ್ರವಾದಂತಹ ಹಸ್ತಗಳು ಮಾಂಗಲ್ಯ ಧಾರಣೆಯನ್ನು ವೀಕ್ಷಿಸೋಣ. ಚಿತ್ರಕೇತುಪ್ರಭಾನಾಭಾನ್ ಸಂಭಾನ್ ಜ್ಯೋತಿಷ್ಮಾಗಸ್ತೇಜಸ್ವಾನಾಥಮಗ್ಯಸ್ತಪನ್ನಮಿತಪನ್ನ रोचनो रोचमान शोभन शोभमान कल्याणाः। ओम। ಅದೆ ಶ್ರೀ ವೆಂಕಟಪತಿ ಅಲಮೇಲು ಮಂಗಯುನು కలిసియున్నారు తమకమున పెండ్లికిని. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కలిసియున్నారు తమకమున పెండ్లికిని. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. సూసకాల పేరంటాండ్లు శోభాన పాడరో, సూసకాల పేరంటాండ్లు శోభాన పాడరో, మోసపోక ఇట్టే ముహూర్తమడుగరో. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కలిసియున్నారు తమకమున పెండ్లికిని. గక్కనను మంగళాష్టకములు చదువరో తక్కక జేగట వేసి తప్పకుండాను. जिज्ञासेर्जनिताय पृथिव्यायो वादिवज्ञ सत्यधर्म व्यानट् यश्चापश्चन्द्राः प्रथमो जजानकस्मै देवाय हविषाः विधेम अभ्यावर्तस्व पृथिवी यज्ञानपयसा सह वपान्ते अग्निरेषितो आरोहत् अग्नयत् शुक्रं यच्चन्द्रं यत्पोतं यच्च यज्ञियम् तद्देवेभ्यो भरामसे निशमोर्जमहमित आदमृतस्य योनिं महिषस्य धाराम् आमाघोषो विषत्वा तनोषु जहामि सेदिमणे राममेवाम्। अग्ने तव श्रवो वयो महिभ्राजन्ते अर्चयो विभावसो बृहद्बाणो शवासा वाचा मुग्ध्यं दधासि दाशुषे कवे पावकवर्च शुक्रवर्च अनोः नवर्च उदयर्षि भानुना पुत्रो मातरा विचरण्युपावसि वृणक्षरोदसे उभे ऊर्जानपाज्जातवेदश्वस्तिभिर्मन्दस्वधितिभिर्हितः एषः सन्दधुर्भोरे वर्पसश्चित्रोतयो वामजाताः निरज्जन्नग्ने प्रथयस्वजन्तुभिरश्मेरायो अमर्त्य सदर्शतस्य वपोषो विराजसि प्रणक्षे स न संकृतम् निष्कर्तारामध्वरस्य प्रचेतसंक्षयन्तग्रादसोमहः रातिं वामस्य सुभगां महेमिषं दधासि स न सिग्रयं ऋतावानं महिषं विश्वदर्शतमग्नज्ञसुम्नाय दधिर पुरोजनाः श्रुत्कर्णज्ञसप्रथस्तमन्त्वा गिरादेव्यं मानुषयुगा आप्यायस्वसमेह तुत विश्वतः स्वामवृष्ण्यं भवावाजस्य सङ्गथे सन्तपयाज्ञासि समोऽयन्त वाजा संवृष्ण्यान्यभिमादिशाः आप्यायमानो अमृताय सोमदिवस्रवाज्ञस्युत्तमानि धिष्वा आप्यायस्वमदिन्तमसोमविश्वेभिरज्ञसुभिः भवानः सप्रथस्तमः सखा वृधे आते वत्सोमनो यमत्परमाच्यत्सधस्थात् अग्ने त्वां कामया गिरां तुभ्यन्ता अङ्गिरस्तमविश्वास्वक्षतयः पृथक् अग्ने कामाययमिर अग्निः प्रियेषु धाम सुकामो भूतस्य भव्यस्य सम्राळे को विराजते। ॐ पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति। अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठते। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा।